अथ श्रीनृसिंहाष्टकम्। ध्यायामि नारसिंहाख्यं ब्रह्मवेदान्तगोचरं भवाब्धितारणोपायं शङ्खचक्रधरं परम्। नीलां रमां च परिभूय कृपारनेन स्तम्भे स्वशक्तिमनघां विनिधाय देव प्रह्लादरक्षणविधाय पतिकृपाते श्रीनारसिंह परिपालय मां च भक्तम्। इन्द्रादिदेवनिकरस्य किरीटकोटिप्रत्युक्तरत्नप्रतिबिम्बितपादपद्म कल्पान्तकालघनघर्जनतुल्यनाद श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लाद ईड्यप्रलयार्कसमन्तवक्त्र हुङ्कारनिर्जितनिशाचरवृन्दनाथ श्रीनारदादिमुनिसङ्घसगीयमान श्रीनारसिंह परिपालय मां च भक्तम्। रात्रिञ्च रात्रिजठरात् परिस्रंस्यमान रक्तं निपीय परिकल्पितसान्त्रमाल विद्राविताखिलसुरोग्रनृसिंहरूप श्रीनारसिंह परिपालय मां च भक्तम्। योगीन्द्रयोगपरिरक्षकदेवदेव दीनार्तहारि विभवागमगीयमान मां वीक्ष दीनशरण्यमगण्यशील श्रीनारसिंह परिपालय मां च भक्तम्। प्रह्लादशोकनिवारणभद्रसिंह नक्तञ्चरेन्द्रमदखण्डनवीरसिंह इन्द्रादिदेवजनसन्नुतपादपद्म श्रीनारसिंह परिपालय मां च भक्तम्। तापत्रयाब्धिपरिशोषणबाडबाग्ने ताराधिपप्रतिनिभाननदानवारे श्रीराजराजवरदाखिललोकनाथ श्रीनारसिंह परिपालय मां च भक्तम्। ज्ञानेन केचिदवलम्ब्य पदाम्बुजन्ते केचित् सुकर्मनिकरेण परे च भक्त्या मुक्तिं गताः खलु जनाः कृपया मुरारे श्रीनारसिंह परिपालय मां च भक्तम्। नमस्ते नारसिंहाय नमस्ते मधुवैरिणे नमस्ते पद्मनेत्राय नमस्ते दुःखहारिणे। इति श्रीनृसिंहाष्टकं सम्पूर्णम्। ಶ್ರೀ ರಾಘವೇಂದ್ರ ಸೋಮವಂಶಿ ವಿರಚಿತ ಶ್ರೀ ನರಸಿಂಹಸ್ವಾಮಿ ಸುಜ್ಞಾನಸಾಗರ ಹಾಗೂ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ನರಸಿಂಹಸ್ವಾಮಿಯ ಮಹಾಯಂತ್ರ ಅತ್ಯಂತ ಶಕ್ತಿಶಾಲಿ ಯಂತ್ರ. ಮಠಾಧೀಶರ, ವೇದ ಪಂಡಿತರ, ಶ್ರೀ ಕ್ಷೇತ್ರಗಳ ಪ್ರಧಾನ ಅರ್ಚಕರ, ಮಾಧ್ಯಮಗಳ ಹಾಗೂ ಸಮಸ್ತ ಭಕ್ತವೃಂದದ ಪ್ರಶಂಸೆ ಪಡೆದಿದೆ. ಯಂತ್ರದ ಜೊತೆ ನಿಮಗಾಗಿ ಉಚಿತ ಉಡುಗೊರೆಗಳು. ಅನೇಕ ಶುಭ ಸಮಾರಂಭಗಳಿಗೆ ಇದು ಅತ್ಯಂತ ಸೂಕ್ತ ಹಾಗೂ ಉಪಯುಕ್ತ ಉಡುಗೊರೆಯೂ ಆಗಬಹುದು. ಈ ಕೂಡಲೇ ಕರೆ ಮಾಡಿ ಅಥವಾ ನಮ್ಮ ವೆಬ್ಸೈಟ್ಗೆ ಭೇಟಿ ನೀಡಿ.